ॐ भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अथ श्रीगणेशस्तोत्राणि पाठम् अहं करिष्यामि। श्रीगणेशपुराणान्तर्गते पाठम् अहं करिष्यामि। हरिः ओं। श्रीगणेशस्तोत्राणि गणेशान्यासहम् आशम्य प्राणायामं सङ्कल्पं च कृत्वं दक्षिणहस्तं वक्रतुण्डाय नमः। वामहस्ते शूर्पकर्णाय नमः। ओष्ठे विघ्नेशाय नमः। अधरोष्ठे चिन्तामणये नमः। सम्पुटे गजाननाय नमः। दक्षिणं पादे लम्बोदराय नमः। वामपादम् एकदन्ताय नमः। शिरासि एकदन्ताय नमः। चिबुकं ब्रह्मणस्पतये नमः। दक्षिणनासिकायां विनायकाय नमः। वामनासिकायां ज्येष्ठराजाय नमः। दक्षिणनेत्रं विकटाय नमः। वामनेत्रं कपिलाय नमः। दक्षिणं कर्णे धरणीधराय नमः। वामकर्णे आशापूरिकाय नमः। नाभो महोदराय नमः। हृदये धूम्रकेतवे नमः। ललाटे मयूरेशाय नमः। दक्षिणं बाहो स्वानन्दवासकारकाय नमः। वामबाहुं सच्चित्सुखधाम्ने नमः। इति मुद्गलपुराणोक्तये गणेशान्यासं। हरिः ओम्। अहं दो संकटहरणं गणेशाष्टकम्। ओमस्य श्रीसङ्कटहरणस्तोत्रमन्त्रस्यं श्रीमहागणपतिर्देवतां सङ्कष्टहरणार्थे जपे विनियोगम्। ॐ ओंकाररूपं त्रयहमेतिं च परं यत्स्वरूपं तुरीयं त्रैगुण्यतीतनीलं कलयाति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरेन्द्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्तीं वं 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 विघ्नराजं भजतीं नजभुजं दक्षिणेऽन्यस्तशुण्डं क्रं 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 क्रोधमुद्रां दलितं रिपुबलं कल्पवृक्षस्य मूलं दं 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 दन्तमेकं ददतिं मुनिमुखं कामधेनवां निषेव्यं धं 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 धारयन्तं धनदमतेदयं सिद्धे बुद्धेदित्यं तं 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 तङ्गरूपं गगनपथिं गतं व्याप्नुवन्तं दिगन्तां क्लीं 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 कारनाथं गलितं मदमिलल्लोलमतालिमालं ह्रीं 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 कारिपिङ्गं सकलमुनिवरधेयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निकुलं नदिकुलं नौमि हें रम्भबिम्बम् लौं लौं लौङ्कारमाद्यं प्रणवमिवं पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपतिं मुनिवरो बाह्यमभयन्तरं चं हुं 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 हेमवन्तं श्रुतिगणितं गुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्योरसिं च विलसत्सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तष्टठठठसहितः पल्लवः सेव्यमाणं मन्त्राणां सप्तकोटिं प्रगुणितं महिमाधारमीशं प्रपद्यम् पूर्वं पीठं त्रिकोणं तदुपरिं रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखां वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदणु भगवतः स्वाङ्गषट्कं षडस्त्रम् अष्टौ शक्तेश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं चं धर्माद्यष्टौ प्रसिद्धां दशदिशिं विदितां वा ध्वजाल्यः कपालं तस्यं क्षत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्ति
भक्तियुक्तजपतिं गणपतिं पुष्पधूपाक्षताद्यं नैवेद्यैर्मोदकानां स्तुतियुतं विलसदं गीतवादित्रयनादं राजानस्तस्य मृत्तम् इव युवतिकुलं दास्यवत् सर्वदास्तिं लक्ष्मी सर्वाङ्गयुक्तं श्वयतिं च सदनं किङ्करा सर्वलोकहं पुत्रा पुत्र्या पवित्रां रणभुविं विजयीं द्यूतवादेऽपि वीरं यस्यैषु विघ्नराजो निवसतिं हृदये भक्तिभागयस्य रुद्रहम् इति शङ्करहरणं गणेशाष्टकं सम्पूर्णं ध्यान सूर्य गणेश भगवान की जय। अथ गणेशाष्टकं सर्वे ऊचुः। यतो अनन्तशक्तिरनन्ताश्च जीवां यतो निर्गुणाद् प्रमेयां गुणास्तिं यतो भाति सर्वं त्रिधां वेदभिन्नं सदा तं गणेशं नमामो भजामहं यतश्चाविरासिं जगत् सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्तां तथेन्द्रादयो देवसङ्घं मनुष्या सदा तं गणेशं नमामो भजामहं यतो वह्निं भानु भवो भूर्जलं च यत् सागराश्चन्द्रमा व्योमवायुः यतः स्थावरं जङ्गमा वृक्षशृङ्गा सदा तं गणेशं नमामो भजामहं यतो दानवाः किन्नरं यक्षशङ्खं यतश्चारणावारणाश्वापदाश्चं यतः पक्षकीटा यतो विरुद्धश्च सदा तं गणेशं नमामो भजामहं यतो बुद्धिर्ज्ञाननाशो मुमुक्षुर्यत्तः सम्पदो भक्तिसन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिं सदा तं गणेशं नमामो भजामहं यतः पुत्रसमपत्यतं वाञ्छितार्थो यतो भक्तविघ्नास्तताम् अनेकरूपां यतः शोकमोहो यतः काम एवं सदा तं गणेशं नमामो भजामहं यतोऽनन्तशक्तिं सशेषो बभूव धराधारणे अनेकरूपे च शक्तः यतो अनेकदां स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामहं यतो वेदवाचो अतिकुण्ठं मनोभिं सदा नेति नेतीति यथा गृह्णन्तिं परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामहं श्रीगणेशवाचं पुनरुचिं गणाधीशं स्तोत्रमेतत् पठन्नरं त्रिसन्ध्यं त्रिदिनं तस्यं सर्वं कार्यं भविष्यतिं यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तुं सोऽष्टसिद्धिर्वाप्नुयातं या पठन्मासमात्रं तु दशवारं दिने दिनं समोचयेदं बन्धगतं राजवध्यं न संशयम् विद्याकामो लभेद विद्यां पुत्रार्थं पुत्रमाप्नुयातं वाञ्छितां लभते सर्वमेकविंशतिवारतं यो जपेत परयां भक्त्यां गजाननपरो नरम् एवमुक्त्वा ततो देवश्चान्तरित्यानं गतः प्रभुं श्रीगणेशपुराणे गणेशाष्टकं सम्पूर्णं ध्यान सूर्य गणेश भगवान की जय। अथ गणेशाष्टकं गणपति परिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रवारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिनां हस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भवभवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखैशोभमानं विदुरः कनकरचितं चित्रं कण्ठदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम् दूरितगजमन्दं वारणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं दधति शशेषु वक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं
त्रिनयनयुतबालिं शोभमालिं विशालमुकुटं मणिसुधालिं मौक्तिकाणां च जालिं धवलकुसुममालयस्य शीर्षर्णशतालिं गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषि महत्तिरूपं पीठमादौ सुदीपं तदुपरिं रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमेतदलपद्मं संस्थितं चारुच्छद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दें वरदविशदशस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तयते चित्तसंस्थं सबलकोटिलशुण्डं चैकटुण्डं द्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाघस्थितं कामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यदचुभूतचित्तरूपं यः पूजयेत् तस्य समस्तसिद्धिं व्यासाष्टकमिदं पुण्यं गणेशस्तवनं निर्णामं पठतां दुःखनाशाय विद्यां संश्रयमश्नुतेम् इति श्रीपद्मपुराणे उत्तरखण्डे व्यासविरचितं गणेशाष्टकं सम्पूर्णं ध्यानशूली गणेश भगवान की जय। अथ गणेशाष्टकम् गजवदन गणेश त्वं विभो विश्वमूर्तिं हरसि सकलविघ्नान् प्रजानां भवति जगतिं पूजा पूर्वमेव त्वदीयं वरदवरं कृपालु चन्द्रमौले प्रसीदं सपदिं सकलविघ्नं यान्तिं दूरे दयालु तव शुचिं रुचिरं श्यान्नमसङ्कीर्तनं चेतम् अत इहं मनुजास्त्वं सर्वकार्यं स्मरन्ति वरदवरं कृपालु चन्द्रमौले प्रसीदं सकलदुरितहन्तं स्वर्गमोक्षादिदातुः सुररिपुवधकर्तुः सर्वविघ्नप्रहर्तुः तव भवतीं कृपातु शेषसम्पत्तिलाभं वरदवरं कृपालु चन्द्रमौले प्रसीदम् तव गणपगुणानां वर्णनेनैव शक्तां जगतिं सकलवन्द्यां शारदा सर्वकालीं तदितरमनुजानां का कथं बालदृष्टिं वरदवर कृपालु चन्द्रमौले प्रसीदं बहुतरमनुजैस्तं दिव्यनाम्नां सहस्रैस्तुतिहुतिकरणेन प्राप्यते सर्वसिद्धिं विधीरयमखिलं वैतन्त्रशास्त्रे प्रसिद्धं वरदवरं कृपालु चन्द्रमौले प्रसीदं त्वदितरदितन्नास्ति सच्चिदानन्दमूर्तिमिति निगदितं शास्त्रं विश्वरूपं त्रिनेत्रं त्वमसि हरिरथं त्वं शङ्करस्त्वं विधातं वरदवरं कृपालु चन्द्रमौले प्रसीदम् सकलसुखदं मायाया त्वदीयां प्रसिद्धां शशधरधर शृणु त्वं तयां क्रीडसेऽहं नट एवं बहुवेशं सर्वदां संविधाय वरदवरं कृपालु चन्द्रमौले प्रसीदं भव इह पुरतस्ते पात्ररूपेण भरतः बहुविध नरलीलां त्वां प्रदर्शयाशु याचिं सपदिं भव समुद्रान् मां समुत्तारयस्वं वरदवरं कृपालु चन्द्रमौले प्रसीदम् अष्टकं गणनाथस्यं भक्तां यो मानवः पठेतं तस्यं विघ्नाः प्रणश्यन्ति गणेशस्यं प्रसादतम् इति जगद्गुरु शंकराचार्य स्वामी श्री शांतानंद सरस्वतीं शिष्य स्वामी श्रीमत्तनंतानंद सरस्वतीं विरचितं गणेशाष्टकं सम्पूर्णं ध्यान बोली गणेश भगवान की जय। अथ गणेश कवचम गौर्यवाचम ऐषो अतिचपलो दत्यान् बाल्येऽपि नाशयति यहो अग्रिं किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानां विदां दुष्टा साधु देवद्रुहः खलाम् अतो वश्यं कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि मुनिरुवाचम् ध्यायेत सिंहगतं विनायकममुं दिग्बाहुमध्ये युगं त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगं भुजं रक्ताङ्गरागं विभं तौर्यं त्वं द्विभुजं शताङ्गरुचिरं सर्वार्थदं सर्वदां विनायकं शिखां पातुं परमात्मा
वरात् परम् अति सुन्दरकायस्तुं मस्तकं सुमहोत्कटं ललाटं कश्यपः पातुं भ्रूयुगं तुं महोदरं नयने भालचन्द्रस्तुं गजाशियशत्वोष्ठपल्लवम् जिह्वां पातु गणक्रीडशिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नहं श्रवणो पाशपाणैस्तु नासिकां चिन्तितार्थदम् गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयम् स्कन्धो पातु गजस्कन्धस्तनो विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बुजठरं महान् धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभं लिङ्गं गुह्यं सदां पातु वक्रतुण्डो महाबलं गणक्रीडो जानुजङ्घ्यम् उरुं मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादो गुल्फो सदावतुं क्षिप्रप्रसादनं बाहुं पाणिं माशाप्रपूरकम् अङ्गुलिश्चं नखान् पातुं पद्महस्तो अरेनाशनम् सर्वाङ्गाणि मयूरेषु विश्वव्यापिं सदावतुम् अणुक्तमपिं यत्तस्थानं धूम्रकेतु सदावतुम् आमोदस्त्वग्रतः पातु प्रमोदं पृष्ठतोवतुं प्राक्ष्यां रक्षतुं बुद्धेश अग्नेय्यां सिद्धिदायकम् दक्षिणस्यामुमापुत्रं नैऋत्यां तु गणेश्वरं प्रतीक्षां विघ्नहर्ता वादं वायव्यां गजकर्णकम् कौबेर्यं निधिपः पायादिशान्यामीशनन्दनः दिवा व्यादेकदन्तस्तं रात्रौ सन्ध्यासु विघ्नहरितं राक्षसासुरवेतालग्रहभूतपिशाचतं पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथां कुलं वपुर्धनं च धान्यं च गृहद्धारः सुतान् सखिन् सर्वायुधत्तरः पौत्राणमयूरेषु अवतात सदां कपिलो अजाविकं पातु गजाश्वादविकटोवतुं भोर्जपत्रं लिखित्वेदं यः कण्ठे धारयेत सुधिं न भयं जायते तस्य यक्षरक्षापिशाचतः त्रिसन्ध्यं जपते यस्तुं वज्रसारतनुर्भवेत् यात्राकाले पठेद यस्तुं निर्विघ्नेन फलं लभेत् युद्धकाले पठेद यस्तुं विजयं चाप्नुयात् ध्रुवं मारणोच्चाटनाकर्षं स्तम्भमोहनकर्मणिं सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलमवाप्नोति साधको न अत्र संशयम् एकविंशतिवारं च पठेत् तावदं दिनानि अहं कारागृहगतं सत्यं राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत् त्रिवारतं स राजानं वशं नीत्वा प्रकृतिश्चं सभां जयेत् इदं गणेशकवचं कश्यपेनं समीरितं मुद्गलाय च तेनाथं माण्डव्याय महर्षयं मह्यं सप्राह कृपयां कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेन अस्यं कृतां रक्षां न बाधा अस्यं भवेत् क्वचित् राक्षसासुरवेतालदत्तं दानवसम्भवाम् इति श्रीगणेशपुराणे उत्तरखण्डे गणेशकवचं सम्पूर्णं ध्यानसुबले गणेश भगवान् की जय। अथ शङ्कष्टनाशनं गणेशस्तोत्रं नारदवाचं प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यमायुकामा अर्थसिद्धयं प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यं यः पठन्नरं न च विघ्नभयं तस्यं सर्वसिद्धिकरं परं विद्यार्थिं लभते विद्यां धनार्थी लभते धनं
पुत्रार्थे लभते पुत्रान् मोक्षार्थिं लभते गतिं जपेद गणपते स्तोत्रं षडभिर्माशय फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयम् अष्टानां ब्राह्मणानां च लिखित्वं यः समर्पयेत् तस्य विद्यां भवेत् सर्वां गणेशस्य प्रसादतम् इति श्रीनारदपुराणे अष्टनाशनं गणेश स्तोत्रं सम्पूर्णं ध्यानस्मृति गणेश भगवान की जय। अथ श्री गणेश महिम्नः स्तोत्रम् अनिर्वाच्यं रूपं स्तवनं नृकरो यत्र गणेतस्तथां वक्षे स्तोत्रं प्रथमपुरुषस्य यात्र महत्तम् यतो जातं विश्वं स्थितमपिं सदा यत्र विलय सकृद्रिगं गृह्णासु निगमनुतः श्रीगणपतिं गणेशं गणेशा शिवमेति च शैवाश्च विविधं रविं सौरं विष्णुं प्रथमपुरुषं विष्णुभजकां वदन्त्येकं शक्तं जगदोदयमूलां परशिवां न जाने किं तस्मै नम इति परं ब्रह्म सकलं तथेशं योगैज्ञां गणपतिर्मिमं कर्मं निखिलं समीमांसां वेदान्तिन इति परं ब्रह्म सकलम् अजां सांख्यं वृत्तिं सकलगुणरूपां च सततं प्रकारतारं न्यायस्तवत् जगतिं बद्धाधियमितिं कथं गेयं बुद्धेः परतर इयं बाह्यसरणिर्यथां धीर्यस्य स्यातं स च तदनुरूपं गणपतिः महतकृत्यं तस्य स्वयमपि महान् सूक्ष्ममनुवदत्यावाणी ज्योतिर्बिन्दुर्गगनसदृशः किंचं सदस्यतम् अनेकास्योपाराक्षिं करचरणोऽन्तर्हृदयस्तथां नानारूपो विविधवदना श्रीगणपतिः अनन्तावः शक्त्यां विविधगुणकर्मैकं समायित्वा साङ्ख्यातानन्ताभिमत्तं फलदोऽनेकविषयम् न यस्यान्तो मध्यो न च भवतिं चादेषु महत्तामलिप्तः कृतवित्थं सकलमपिं खं वत्स च पृथकं स्मितः संस्मर्तॄणां सकलहृदयस्तं प्रियकरो नमस्तस्मै देवाय च सकलवन्द्याय महतिं गणेशाद्यं विजं दहनवनितां पल्लवयुतं मनोश्चैकारणो अयं प्रणवसहितोऽभीष्टफलदं सविन्दोश्चाद्यं गणकऋषिछन्दोऽस्यं चरणचितं सदेवः प्रागबीजं वियदपिं च शक्तिर्जपकृताम् गकारो हेरम्बसगुण इतिं पुणेर्गुणमयो द्वित्तापयैको जातः प्रकृतिपुरुषो ब्रह्म हि गणः स चेशश्चोत्पत्तिं स्थितिं लयकारो अयं प्रथमको यतो भूतं भव्यं भवति पतिरिषो गणपतिं गकारः कण्ठोर्ध्वं गजमुखसमो मर्त्यसदृशो णकारः कण्ठदो जठरसदृशाकार इति चम् अधोभागः कट्यां चरण इति हिंसोऽस्यं च तनुर्विभाति तं नाम त्रिभुवनसमं भूर्भुवः स्वम् गणेशेति त्रयर्णात्मकमपि वरं नाम सुखदं सकृत्प्रोक्षैरुच्चारितमितिं निधिर्भिः पावनकरम् गणेशस्यैकस्यं प्रतिजपकरस्यास्यं सुकृतं न विख्यातो नाम्ना सकलमहिमा कीदृशविधम् गणेशेत्याहं यः प्रवदतिं महोस्तस्यं पुरतः प्रपश्यस्तद्वक्त्रं स्वयमपि गणस्तिष्ठतिं तदां स्वरूपस्यं ज्ञानं त्वमुक इति नाम्ना अस्यं भवतिं प्रबोधः सुप्तस्य त्वखिलमिहं सामर्थ्यममुनाम् गणेशो विश्वे अस्मिन् स्थितं इह च विश्वं गणपतो गणेशो यत्रास्ते धृतिं मतिरणैश्वर्यमखिलं समुक्तं नामैकं गणपतिपदं मङ्गलमयं तदेकास्यं दृष्टे सकलविबुधाशयेक्षणसमम्
बहुकलेशे व्याप्तस्मृतं मुक्तगणेशेश हृदये क्षणात् कलेशान्मुक्तो भवति सहसा बभ्रचयवत् वने विद्यारम्भे युधिं रिपुभये कुत्रगमने प्रवेशे प्राणान्ते गणपते पदं चाशु विशतिम् गणाध्यक्षो ज्येष्ठः कपिल अपरो मङ्गलनिधिर्दयालुर्हेरम्बुवरद इति चिन्तामणिरज वराणीशो धुन्धिर्गजवदनामा शिवसुतो मयूरेषु गौरीतनयम् इति नामानि पठतिम् महेशो अयं विष्णुशकविरवीरेन्दुः कमलजक्षितेशय्यो स्तोत्रं बह्वीश्वसन इतिङ्खं त्वद्दिरुदधे कुजस्तार शुक्रो गुरुरुबुद्धो गोश्चं धनदो यमापाशिकाव्य शनिरखिलरूपो गणपतिं मुखं बाह्रिः पादो हरिरपिं विधातां प्रजननं रविर्नेत्रं चन्द्रो हृदयमपिं कामुवस्य मदनं करो शक्रकट्यामवनिरुद्धरं भाति दशनं गणेशस्याशनवैकृतो मय्यवपुश्चैव सकलम् अनर्घ्यालङ्कारैरुणवसुणैर्भूषितं तणुकरीन्द्राश्चं सिंहासनमुपगतो भाति बुद्धिराटम् स्मितः स्यात् तन्मध्ये अप्योदितं रविबिम्बोपं रुचिस्थितां सिद्धिर्वामे मतिरितरगां चामरकरां समन्तातस्यासन् प्रवरमणि सिद्धां सूर्यगणा प्रशंसन्तीत्यग्रें विविधतनोतिभिं शाञ्जलिपुटाम् विद्यौजार्घ्यै ब्रह्मादिभिरनुवृतं भक्तनिकरैर्गणक्रीडामोदप्रमुदं विकटात्यैर्सहचरम् वसिष्ठवाद्यष्टादशदिगखिलाल्लोलमनुवागधृतिः पादो खड्गोऽञ्जनरसबला सिद्ध्य इमा सदा पृष्ठं तिष्ठयन्तन्निमिषदृशस्तन्मुखलयां गणेशं सेवन्ते अप्यतीर्णिकटसूपायनकरां मृगाङ्कास्यां रम्या प्रभृति गणिकां यश्चं पूरितः सुसङ्गीतं कुर्वन्त्यपिं कुतुकगन्धर्वसहिता मुदा पारुणात्रेत्यनुपमपदं दौर्विगलितं स्थितं जातं चित्रं शरणमवलोक्यास्यं विमलम् हरेण अयं ध्यातस्त्रिपुरमथनं चासुरवधिं गणेशः पार्वत्यां बलिविजयकालेऽपि हरिणां विधात्रां संश्लिष्टाभूरिगपतीनां क्षोणिधरणे नरसिद्धो मुक्तं त्रिभुवनजयं पुष्पधनुषाम् अयं सुप्रसादसुर एव निजानन्दभुवने महान् श्रीमानाद्यं लघुतरगृहे रङ्कसदृशः शिवद्वारे द्वास्थो नृपम् इवं सदा भूपतिगृहे स्थितो भूत्वा माङ्कं शिशुगणपतिर्लालनपरम् अमुष्मिणसन्तुष्टिगजवदन एवापि विबुधं ततस्तसन्तुष्टास्त्रिभुवनगताश्वयोर्बुद्धगणा दयालुर्हेरम्बुन च भवतीं यस्मिंश्च पुरुषं वृथां सर्वं तस्य प्रजननमत्तः सान्द्रतमसिम् वरेण्यो भूषुण्डिर्भृगुं गुरुं कुजां मुद्गलमुखा ह्यापारस्तदभक्तां जपहवनपूजास्तुतिपरा गणेशो अयं भक्तप्रियम् इति च सर्वत्र गदितं विभक्तिर्यत्रास्ते स्वयमपिं सदा तिष्ठति गणम् मृदकाश्चिद्ध्यातोश्चदं विलेखितं वापि दृशदस्मृताव्याजानमूर्तिं पतिं यदिं बहिर्ज्ञेन सहसाम् अशुद्धोऽद्धां द्रष्टां प्रवर्ततिं तदा वां गणपते श्रुतः शुद्धो मर्त्यो भवतिं दोरिताद्विस्मय इतिम् बहिर्द्वारस्योर्ध्वं गजवदनवशर्मेन्धनमयं प्रशस्तं वाकृत्वं विविधकुशलैस्तत्र निहत्तं
प्रभावा तन्मूर्त्यां भवति सदनं मङ्गलमयं त्रिलोक्यानन्दस्तां भवति जगतो विस्मय इतिम् शीते भाद्रीं मांसीं प्रति शरदिं मध्याह्नसमये मृदो मूर्तिं कृत्वां गणपतितिथोदुन्धे सदृशीं समर्चन्तयुतसाः प्रभवतीं महान् सर्वसदने विलोक्यानन्दस्तां प्रभवतीं नृणां विस्मयितीम् तथा ह्यैकः श्लोको वर्यते महिम्नो गणपतेः कथं स श्लोकेऽस्मिन् सुतमितिं भवेत् सम्प्रपठितम् स्मृतं नामाश्रयैकं सकृते तमनन्ता हि यस्समं यतो यस्यैकस्यं स्तवनसदृशं नान्यत्पदाम्बरम् गजवदन विभुं यद्वर्णितं वैभवं ये त्विहं जनुषिममित्थं चारुतद्वर्षयाशुं तमसिं च करुणाया सागराकृतस्नदाताप्यतिं तव भृतकोऽहं सर्वदा चिन्तकोऽस्मि सोस्तोत्रं प्रपठितुं नित्यमेतद्देव स्वानन्दं प्रतिगमने अपय्यं सुमार्गः संचिन्त्यं स्वमनसिं सत्पदारविन्दं तथा प्रियाग्रेस्तवनफलं न ते करिष्यम् गणेशदेवस्य महात्म्यमेतद् यः श्रावयेद् वापिं पठेञ्चं तस्यं क्लेशालयं यान्ति लभेच्च शीघ्रं स्त्रीपुत्रविद्यार्थं गृहं च मुक्तिम् इति श्रीपुष्पदन्तविरचितं गणेशमहिम्ना स्तोत्रं सम्पूर्णं ध्यानशूल्य गणेश भगवान् की जय। अथ गणेशाष्टोत्तरशतनाम स्तोत्रं यमवाचम् गणेश हेरम्ब गजाननेति महोदर स्वानुभवप्रकाशिं वरिष्ठं सिद्धिप्रियं बुद्धिनाथं वदन्तमेवं तयजतं प्रभीता अनेकविघ्नान्तकवक्रतुण्डं स्वसङ्गिवाशेश्चं चतुर्भुजेतिं कविशं देवान्तकनाशकारिन् वदन्तमेवं त्यजतं प्रभीता महेशसूनो गजदैत्यशत्रुं वरेण्यसूनो विकटं त्रिनेत्र परेश पृथ्वीं धर एकदन्तं वदन्तमेवं त्यजतं प्रभीता प्रमोदमोदेति नरान्तकार्यं षडूर्मिहन्तर्गजकर्णढुण्डे द्वन्द्वारिसिन्धो स्थिरभावकारिण वदन्तमेवं त्यजतं प्रभीता विनायकं ज्ञानविघातशत्रुं पराशरस्यात्मजं विष्णुपुत्रम् अनादिपूजाकुगं सर्वपूज्यं वदन्तमेवं त्यजतं प्रभीताम् विद्येज्जलम्बोदरधूम्रवर्णं मयूरपालेति मयूरवाहिनः सुरासुरैर्सेवितपादपद्मं वदन्तमेवं त्यजत प्रभीताम् वरिन्महाकुध्वज शूर्पकर्णं शिवाजसिंहस्तनन्तवाहं दित्यौजविघ्नेश्वरं शेषनाभिं वदन्तमेवं त्यजतं प्रभीता अणोरणीयो महत्तो महीयो रवेर्जं योगेशज जयेष्ठिराजं निदेशमन्त्रेण च शेषपुत्रं वदन्तमेवं त्यजतं प्रभीताम् वरप्रदातरदितेश्चं शुनो परात्परज्ञानदतारिवक्त्रं गुहाग्रजं ब्राह्मणं पार्श्वपुत्रं वदन्तमेवं त्यजतं प्रभीताम् सिन्धोश्च शत्रुं परशुप्रयाणिं शमीशपुष्पप्रियविघ्नहारिन् दुर्वाभरैरर्चितं देवदेवं वदन्तमेवं त्यजतं प्रभीताम् धिया प्रदातश्च शमीप्रियेतिं सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेतिं वदन्तमेवं त्यजतं प्रभीता द्विधां चतुर्थे प्रियकश्यपाश्चं धनप्रदं ज्ञानपदप्रकाशिन् चिन्तामणे चित्तविहारकारिणं वदन्तमेवं त्यजतं प्रभीताम्
यमस्य शत्रुं ह्याभिमानशत्रुं विधेर्जहन्तः कपिलस्य सूनं विदेह स्वानन्दजयोगयोगं वदन्तमेवं त्यजतं प्रभीता गणस्य शत्रुं कपिलस्य शत्रुं समस्तभावज्ञ च बालचन्द्र अनादिमध्यान्तमयं प्रचारिन् वदन्तमेवं त्यजतं प्रभीताम् विभो जगद्रूप गणेश भूमन् पुष्टे पते आकुगतेति बोध करतुश्च पादुश्च तु सङ्गरेतिं वदन्तमेवं त्यजतं प्रभीताम् इदमष्टोत्तरशतं नाम्नां तस्य पठन्ति ये शृण्वन्ति तेषु वैभीताः कुरु त्वं प्रवेशनम् भुक्तिं मुक्तिं प्रदं धनधान्यप्रवर्धनं ब्रह्मभूतकरं स्तोत्रं जपन्तं नित्यमादरात् यत्र कुत्रं गणेशस्य चिह्नयुक्तानि वैभटा धामानि तत्र संभेता कुरु त्वं प्रवेशनम् इति मुद्गलपुराणे यमदूतसंवादे गणेशाष्टोत्तरशतनामस्तोत्रं सम्पूर्णं ध्यासुले गणेश भगवान की जय। अथ गणेशसहस्रनामस्तोत्रं व्यासवाचम् कथं नाम्नां सहस्रं स्वं गणेशम् उपदिष्टवान् शिवाय तन्ममाचक्ष्वं लोकानुग्रहतत्परं ब्रह्मवाचम् देव एवं पुरारातिः पुरत्रयं जयोद्यमे अनर्चतानादगणेशस्यं जातु विघ्नकुलः किलं मनसा स विनिर्धार्यं ततस्तद्विघ्नकारणं महागणपतिं भक्त्यां समभ्यर्चं यथाविधिं विघ्नं प्रशमनोपायमप्रेक्षदपराजितः सन्तुष्टः पूजयां शम्भोर्महागणपतिः स्वयं सर्वविघ्नैकहरणं सर्वकामफलप्रदं ततस्तस्मै स्वकं नाम्नां सहस्रमिदमब्रवीत्। ओम अस्य श्री महागणपते सहस्रनामस्तोत्रं मंत्रस्य महागणपते ऋषिः अनुष्टुप्छन्दः महागणपते देवतां गं बीजं हुं शक्तिः स्वाहा कीलकं चतुर्विध पुरुषार्थं सिद्ध्यर्थ जपाद विनियोगहं न्यासम्। ओम गांगुष्ठाभ्यां नमः हृदयाय नमः। ओम गिं तर्जनीभ्यां नमः शिरसे स्वाहम्। ओम गुं मध्यमाभ्यां नमः शिखाय वसतम्। ओम गयानामिकाभ्यां नमः कवचाय हुम्। ओम गौं गणाष्टिकाभ्यां नमः गणेष्टिकाभ्यां नेत्रत्राय वसतम्। ओम गः करतलग्रपृष्ठाभ्यां नमः अस्त्राय पटं तिन्यास हरिः ओम महत्यानम्। पंचवक्त्रो दशभुजो भालचन्द्रः शशिप्रभ मुण्डमाल सर्पभूषो मुकुटाङ्गदभूषणम् अगन्यर्कं शशिनो भावेस्तेरस्कुर्वणं दशायुधं मानसोपचारे सम्पूज्यं लं पृथिव्यात्मकं गन्धं कल्पयामि नमः। हरिः ओम्। श्रीमहागणपतिरुवाचम्। ओं गणेश्वरो गणक्रीडो गणनाथो गणाधिपम् एकदृष्टो वक्रतुण्डो गजवक्त्रो महोदर लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखं दुर्मुखो बुद्धो विघ्नराजो गजाननः भीम प्रमोद आमोद सुरानन्दो मदोत्कटं हेराम्ब शम्बर शम्भोर्लम्बकर्णो महाबलम् नन्दनो अलम्पटो अभिरुर्मेघनादो गणञ्जयं विनायकं विरूपाक्षं धीरशूरो वरप्रदं महागणपतिर्बुद्धिप्रियं क्षिप्रप्रसादनः रुद्रं प्रियो गणाध्यक्षम् उमापुत्रो अघनाशनं कुमारगुरुरीशानपुत्रं मूषकवाहनं सिद्धिप्रिय सिद्धिपते सिद्धिं सिद्धिविनायकम् अभिघ्नस्तुम्बुरुं सिंहवाहनो मोहिनीप्रियं कटङ्को राजपुत्रं शालकसम्मेतोमितं
कूष्माण्डसामसम्भूतिर्दुर्जयो धुर्जयो जयं भूपतिर्भुवनपणपतिर्भूतानां पतिरव्ययम् विश्वकर्तं विश्वमुखो विश्वरूपो निधिर्गृणे कविः कवीनामिरेशभो ब्रह्मणां ब्रह्मणस्पतिं जयेष्ठराजो निधिपतिर्निधिप्रियपतिप्रियं हिरण्मयं पुरान्तस्थः सूर्यमण्डलमध्यगम् कराहतिं ध्वस्तं सिन्धुं सलिलपूषदन्तभीतम् उमाङ्कैलिं कुतुकीं मक्तिदः कुलपालनं किरीटिकुण्डलिं हारिं वनमाली मनोमय वैमुख्यहतं दैत्यश्रीपादाः तेजितक्षिति सद्यो जातस्वर्णमोक्षं मेखलिं दुर्निर्मितहृतम् दुःस्वप्नहृतप्रहसनो गुणिं नादप्रतिष्ठितः स्वरूपः सर्वनेत्राधिवासो वीरासनाश्रयं पीताम्बरः खण्डरदः खण्डेन्दुकृतशेखरं चित्राङ्कश्यामदश्नो भालचन्द्रश्चतुर्भुजम् योगाधिपस्तारकस्थः पुरुषो गजकर्णकं गणाधिराजं विजयास्थिरं गजपतिध्वजं देवदेवः स्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादोन्नतभिन्नबलाहकः वराहरदणो मृत्युञ्जयं व्याघ्रजिणाम्बरं यक्षाशक्तिधरो देवत्रातं दैत्यविमर्दन शम्भुवक्त्रोद्भव शम्भुकोपहां शम्भुहास्यभुं शम्भुतेजा शिवाशोकहरिं गौरीसुखावः त्वमाङ्गमलयो गौरी तेजो भूस्वर्धूणिभवं यज्ञकायो महानादो गिरिवर्ष्मां शुभाननं सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्ध्यां ककूपश्रुति ब्रह्माण्डकुम्भश्चिद्योमभालसत्यशिरोर्व जगज्जन्मलयोन्मेषं निमेषम् अगन्यर्कसोमदृक् गिरीन्द्रैकरदो धर्मोष्टं सामभृङ्गितः ग्रहरक्षदर्शनो वाणिजिह्वं वासवनाशिकः कुलाचलाशसोमर्कघण्टो रुद्रशिरोधरं नदीनदभुजं सर्पाङ्कगुलिकः तारकानखं भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटं व्योमनाभिं श्रीहृदयो मेरुपृष्ठोर्णवोदरं कोक्षिस्थं यक्षगन्धर्वं रक्षकिन्नरमानुषं पृथ्वीं कटे सृष्टलिङ्गं शैलोरुद्रस्त्रजाणुकं पातालजङ्घं मुनिपातकालाङ्गुष्ठस्त्रयित्तणुं ज्योतिर्मण्डललाङ्गूलो हृदयाल्लाननिश्चलम् हृतपदं कर्णिकाशालिं वियत्केलिं सरोवरं सभक्तकं ध्याननिङ्गडः पूजावारे निवारितं प्रतापि कश्यपसुतो गणपं विष्टपिम्बलिं यशस्वीं धार्मिकस्वोजा प्रथमेश्वरं चिन्तामणिद्वीपपतिं कल्पद्रुमं वनालयं रत्नमण्डपमध्यस्थं रत्नसिंहासनाश्रयम् तीव्रशिरोघृतपदं ज्वालिनी मौलिलालिता नन्दा आनन्दितं पीठश्रीं भोर्गदाम्भूषितासनं सकामदायिनीं पीठं स्फुरदुग्रासनाश्रयं तेजोवते शिरोरत्नं सत्यनित्यावतंसिता सविघ्ननाशिनी पीठं सर्वशक्त्यम्बुजाश्रयं लिपि पद्मासनाधारुं बर्हे धामत्रयाश्रयम् उन्नतप्रपदं गूढगुल्फसंवृत्तपार्ष्णिकं पीणजङ्घं श्लेष्ठजाणो स्थूलोरुपृण्णमत्कटे निम्नाभिं स्थूलकोक्षिं पीनवक्षां बृहद्भुजा पीनस्कन्धं कम्बुकण्ठो लम्बोष्ठो लम्बनासिकं भग्नवामरदस्तुङ्गं सव्यदन्तो महाहणो ह्रयस्वणित्रयशूर्पकर्णोन्निबीडमस्तकं स्तवकाकारकुम्भाग्रो रत्नमालैर्निरङ्कुशं सर्पहारकटे सूत्रसर्पयज्ञोपवीतवान् सर्पकोटिरकटकसर्पग्रैवेयकाङ्गदं
सर्पकक्ष्योदराबन्धः सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणम् रक्तैक्षणो रक्तकरो रक्ततालभोष्ठपल्लवः श्वेताम्बरधरं श्वेतमाल्यविभूषणं श्वेतातपत्ररुचिरः श्वेतचामरविजितं सर्वावयवसम्पूर्णं सर्वलक्षणलक्षितं सर्वाभरणशोभाढ्यः सर्वशोभां समन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदैवकरः शारङ्गीं बीजापुरीगदाधरम् इक्षुचापधरः शूलिं चक्रपाणिः सरोजवृत्तं पाशिं घृतोत्पलः शालिं मञ्जरीवृतः स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशीम् अक्षमालाधरो ज्ञानमुद्रावानमुदगरायुधम् पूर्णपात्रीं कम्बोधरो विधृतालीसमुद्गतहं मातुलिङ्गधरं च्युतं कलिकावृत्तकुठारवान् पुष्करस्थं स्वर्णघट्टिं पूर्णरत्नाभिवर्षकं भारते सुन्दरी नाथो विनायकं रतिप्रियः महालक्ष्मी प्रियतमा सिद्धलक्ष्मी मनोरमा रमा रमेशपूर्वाङ्गो दक्षिणो मामहेश्वरं महावराह वामाङ्गो रतिकन्दर्प पश्चिमम् आमोदमोदजननः सप्रमोदं प्रमोदनं समेधितं समृद्धिश्रीं वृद्धिं सिद्धिं प्रवर्तकः दत्तसौमुख्यं सुमुखः कान्तिकन्दलिताश्रयः मदनावर्त्याश्रिताङ्घ्रिग्रहकृतदौर्मुख्यदुर्मुखं विघ्नसम्पल्लवोपपघ्नः सेवेन्द्रमदद्रवः विघ्नकृन्निघ्नचरणो द्राविणी शक्तिशत्कृतं तीव्रां प्रसन्ननयनो ज्वालिनी पालितैकदृकं मोहिनी मोहनो भोगदादेयेणी कान्तिमण्डितं कामिनी कान्तवक्त्र श्रीरथे स्थितं वसुन्धरं वसुन्धरां वन्दन्नत्यं महाशङ्खं निधिप्रभुं नमत्वं सुमते मौलिं महापद्मनिधिप्रभुं सर्वसद्गुरुसंसेव्य शोषेशकेशहृदाश्रयं शाणमूर्धां देवेन्द्रशिखां पवननन्दनम् अग्रं प्रत्यग्रं नयनो दिव्यास्त्राणां प्रयोगवित् ऐरावत्तादिशर्वांशां वारणावर्णप्रियं वज्राग्रस्त्रपरिवारो गणचण्डसमाश्रयं जया जय परिवारो विजया विजयावहम् अजितार्चितपादाब्जो नित्यानित्यावतंसितः विलासिनी कृतोल्लासशौण्डिसौन्दर्यमण्डितः अनन्तानन्दसुखदः सुमङ्गलं सुमङ्गलः इच्छाशक्तिज्ञानशक्तिं क्रियाशक्तिनिवेनिसेवितं सुभगा संश्रितपदो ललिता ललिताश्रयं कामिनी कामनः कामं मालिनीं केलीलालितः सरस्वत्याश्रयो गौरी नंदन श्रीनिकेतन गुरुगुप्तपदो वाचा सिद्धो वागेश्वरीपति नलिनी कामुको वामा रामो ज्येष्ठा मनोरमा रौद्री मुदित्रपादाब्जो हुम्बेजस्तुण्डशक्तिकः विश्वादिजननत्राण स्वाहा शक्तिशकीलकः अमृताब्धे कृतावासो मदघूर्णितलोचन उच्छिष्टगणेषु गणनायकः सर्वकालिकसंसिद्धिर्नित्यशैवो दिगम्बर अनपायो अनन्तदृष्टिं रप्रमेयो जरामर अनाविलोम अप्रतिरतो याह्यचैतो अमृतमक्षरम् अप्रतक्कर्यो अक्षयो अजय्यो अनाधारो अनामयो मलः अमोघसिद्धैरद्वैतम् अघोरम् अप्रमित्ताननः अनाकरो अब्धिभूम्यग्निं बलघ्नो व्यक्तलक्षणम् आधारपीठ आधार आधारादयवर्जितम्
आको केतन आशापूरक आकु महारथ इक्षुसागरमध्यस्थम् इक्षुभक्षणलालस इक्षुचापातिरेकश्रीमृपो इक्षुं चापनिषेवितम् इन्द्रगोपं समानश्रीम्रेन्द्रनीलसमद्युते इन्दीवरदलश्याम इन्दोमण्डलनिर्मल एधमप्रियम् इडाभागम् इरधामेन्द्रिराप्रियम् इक्ष्वाकु विघ्नविह्वंसिम् इति कर्तव्यतेप्सिता ईशानमौलिरीशान ईशानसूत इत्यहम् ईषणात्रयकल्पान्तम् इहामात्र विवर्जितम् उपेन्द्र उडुभृन्मौलिरुण्डैरकबलिप्रियम् उन्नतान् उत्तङ्गम् उदारत्रिदशाग्रणि ऊर्जस्वाणोष्मलमदम् उहापोह दुरासद ऋगयजुः श्याम शम्भूतिं वृत्तिं सिद्धिं प्रदायकम् ऋतुचित्तैकसुलभं ऋणत्रयं विमोचकः लुप्तविघ्नस्वभक्त्यां लुप्तशक्तिः सुरद्विषां लुप्तश्रीर्विमुखार्चाणं लुप्ताविस्फोटनाशनम् एकारपीठमध्यस्थम् एकपादकृतासनम् एजिताखिलदैत्यश्रीरेधिताखिलसंशयम् ऐश्वर्यनिधैरैश्वर्यं मैहिकाममोऽस्मिकप्रद ऐरं मदं सम्मोहमेशम् ऐरावतं निभाननम् ओङ्कारवाच्य ओङ्कारम् ओजस्वनौषधीपते औदार्यनिधिरोधक्तयधौर्यम् औणत्यन्नेश्वरम् अङ्कुशसुरनागाणामङ्कुशं सुरविद्वेषाम् अहसम्मतं विसर्गान्तं प्रदेशं परिकीर्तितः कमण्डलोदरकल्पकपर्दिं कलभाननम् कर्मसाक्षी कर्मकर्तं कर्म कर्मफलप्रदं कदम्बगोलकाकारः कुष्माण्डगणनायकं कारुण्यदेहं कपिलः कथकः कटिसूत्रभृतं खर्व खड्गप्रिय खड्गखान्तान्तस्थः निर्मलः खल्वाटशृङ्गनिलयं खट्टिवाङ्गिं खदुरासदः गुणाद्यं गणो गस्तं गद्यं पद्यं सुधार्णव गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वज गुह्याचार्यरतो गुह्यो गुह्यागमनिरूपितं गुहाशयो गुहाब्धिरस्थो गुरुगम्यो गुरोर्गुरो घण्टा घर्घरी कामालिं घटकुम्भो घटोदर चण्डश्चण्डेश्च वरसोहृन् चण्डेश्चण्डविक्रमम् चरचरपतिं चिन्तामणिं चर्वणलालसं छन्दश्छन्दोवपुश्छन्दं दुर्लक्ष्यश्छन्दविग्रह जगत्यौणिर्जगत्साक्षिं जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुं जल्लोलसत्याणाजङ्कारिं भ्रमराकुलम् टङ्कारस्फारसङ्ग्रावष्टाङ्कारिं मणेन पुरं ठड्डवयोपल्लवान्तस्तं सर्वमन्त्रैकसिद्धिदं डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियं ढक्कानिनादमुदितं ढोको ढुण्डिविनायकं तत्त्वाणां परमं तत्त्वं तत्त्वं पदनिरूपितं तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणौ स्थाणौ प्रियस्थातास्तावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानवमोहनं दयावान दिव्यविभवो दण्डभ्रेदण्डनायकं दन्तप्राभिन्नभ्रमालों दत्तिवारणधारणं द्रष्टा लग्नद्वीपघटं दैवार्थनृगजाकृति धनधान्यपतिर्धन्यो धनदो धरणीधरं ध्यानैकप्रकटोध्येयोध्यानं ध्यानपरायण नन्द्यो नन्दीप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योमः परं धामं परमात्मा परं पदं
परात्पर पशुपतेः पाशुपाशविमोचकः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमं पद्मप्रसन्ननयनः प्रणताज्ञानमोचनं प्रमाणं प्रत्ययातीतः प्रणताल्ते निवारणं फलहस्तः पणिपत्तिं फत्कारफाणितप्रियं बाणार्चिताङ्गघ्रेयुगलो बालकेलिं कुतूहलिं ब्रह्मार्चितपदं ब्रह्मचारिं बृहस्पतिं बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्तप्रियं बृहन्नादाग्र्यचत्कारो ब्रह्माण्डामवल्लिमेखलम् भ्रुक्षेपदत्तं लक्ष्मीकुं भग्रो भद्रो भयापः भगवान् भक्तिसुलभं भूतेदो भूतिभूषणं भव्यो भूतालयो भोगदातां भ्रूमध्यगोचरं मन्त्रो मन्त्रपतिर्मन्त्रीं मदमत्तमनोरमः मेखलावानमन्दगतिर्मतिमत्तकमलक्षणं महाबलो महावीर्यो महाप्राणो महामणाम् यज्ञो यज्ञपतिर्यज्ञगोप्तां यज्ञफलप्रदः यशस्करो योगगम्यो याजिको याजकप्रियं रसोरसप्रियो रस्योरञ्जको रावणार्चितं रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदं लक्ष्यं लक्ष्यप्रदो लक्ष्योल्लयस्थो लल्लड्डुकप्रियं लानप्रियं लाशीयपरं लाभकृत्तलोकविश्रुतम् वरेण्यो बर्हिणवदनो वन्द्यो वेदान्तगोचर विकर्तां विश्वतश्चक्षुर्विधाता विश्वतोमुखं वामदेवो विश्वनेतं वज्रीवज्रनिवारण विश्वबन्धन विश्वकम्भाधारो विश्वेश्वरप्रभुं शब्दब्रह्म समप्राप्यं शम्भुशक्तिगणेश्वरं शास्तां शिखाग्रनिलयं शरण्यशिखरीश्वरम् षडऋतुकुसुमस्रग्विं षडाधार षडक्षरं संसारपत्यं सर्वज्ञ सर्वभेषजभेषजं सृष्टिस्थितिलयक्रीडसुरकुञ्जरभेदन सिन्दूरितं महाकुम्भं सदसदयुक्तिदायकं साक्षी समुद्रमथनं स्वसंवित्यं स्वदक्षिणं स्वतन्त्रः सत्यसङ्कल्प सामगानरतः सुखिम् हंसो हस्ते पिशाचेशो हवनं हव्यकवियभुकं हव्यो हूतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगम् क्षत्राधिपक्षमा भरतां क्षमा परपरायणं क्षिप्रक्षेमकरः क्षेमानन्दः क्षोणीसुरद्रुमः धर्मप्रदो अर्थदः कामदातां सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदम् आभिरूप्य करो वीरश्रीपदो विजयप्रदं सर्ववश्यकरो गर्भदोषहां पुत्रपौत्रदः मेधादः कीर्तिदः शोकहारिं दौर्भाग्यनाशनं प्रतिवादेमुखस्तम्भोरुष्टचित्तप्रसादनः पराभिचारशमन दुःखभञ्जनकारकं लवसृष्टिः कलाकाष्ठां निमेष तत्परक्षणः घटे मुहूर्तप्रहरो दिवानक्तमहर्निशं पक्षो मासो अयणः वर्षं युगं कल्पो महालयं राशिस्तारां तिथिर्योगो वारः करणमंशकं लग्नं होरं कालचक्रं मेरु सप्तर्षयो ध्रुवः राहुर्मन्दः कविर्जीवो बुद्धो भौमः शशिरवि कालः सृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत् भूरापोऽग्निर्मरुदं व्योमा अहङ्कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णु शिवो रुद्र एंशः शक्तिः सदाशिवम् त्रयोदशा पितरः सिद्धां यक्षां रक्षांसि किन्नरः सत्यं विद्याधरा भूतां मनुष्यं पशवः खगाः समुद्राः सरितः शैलाम्भूतं भव्यं भवोद्भवं साङ्ख्यं पाताञ्जलं योगपुराणानि श्रुतिं स्मृतिः वेदाङ्गानि सदाचारो मीमांसां न्यायविस्तरम् आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम् वैखानसं भागवतं सात्वतं पाङ्ख्यरात्रिकं शैवं पाशुपतं कालामुखं भैरवशासनं शक्तं वैनायकं सौरं जैनमार्हतसंहितां सदसदव्यक्तमव्यक्तं सचेतनमचेतनं
परमचेतनं बन्धो मोक्षः सुखं भोगो योगः सत्यमणुर्महान् स्वस्तिं हुं पटस्वधा स्वाहा षडङ्गो षड्वर्णवशरणमहम् ज्ञानं विज्ञानमानन्दो बोधसंविक्षमो यमः एकाक्षरत्तारम् एकाक्षरपरायणम् एकाग्रधीरेकवीरम् एकानेकस्वरूपत्रिकं द्विरूपो द्विभुजो दैयक्षं द्विरथो द्विपरक्षकहं द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयतिगं त्रितामात्रिकरस्त्रैतां त्रिवर्गं फलदायकं त्रिगुणात्मा त्रिलोकादिं स्त्रीशक्तिशस्त्रिलोचनं चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखं चतुर्विद्योपयामयं चतुर्वर्णाश्रमाश्रयं चतुर्विद्धवचो वृत्तिं परिवृत्तिं प्रवर्तक चतुर्थीं पूजनप्रीतं चतुर्थीं तिथिसम्भवं पञ्चाक्षरात्मां पञ्चात्मा पञ्चास्यं पञ्चकृत्यकृतं पञ्चाधार पञ्चवर्ण पञ्चाक्षरपरायण पञ्चताल पञ्चकर पञ्चप्रणव भाषि भावितम् पंचब्रह्ममय स्फूर्तिः पञ्चावरणवारितं पञ्चभक्ष्यं प्रिय पञ्चबाण पञ्चशिवात्मकं षड्कोणापीठ षट्चक्रधाम षड्ग्रन्थिभेदकं षडध्वं भवान्तं विहुवंशीं षडङ्गुलमहाहृदं षण्मुखभ्रातं षड्शक्तिपरिवारितं षडैवैरिवर्गविघुवंशीं षडूर्मिभयभञ्जनं षट्कदूरः षट्कर्मनिरत षडरसाश्रयं सप्तपातालचरण सप्तद्वीपोरुमण्डलं सप्तस्वरलोकमुकुट सप्तसप्तैवरप्रदं सप्ताङ्गराज्यसुखद सप्तर्षिगणमण्डिता सप्तश्छन्दोनिधिं सप्तहोतां सप्तस्वराश्रयं सप्ताधिकेलिकासारं सप्तमात्रे निवेशेविता सप्तश्छन्दो मोदमद सप्तश्छन्दोमुखप्रभम् अष्टमूर्तिं ध्येयमूर्तिरष्टप्रकृतिं कारणम् अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासन अष्टशक्तिं समृद्ध श्रीरष्टैश्वर्यं प्रदायकम् अष्टपीठोपपीठश्रीमष्टमात्रिं समावृत अष्टभैरवसभ्यो अष्टं वसुवन्द्यो अष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यं हविप्रिय नवनागशरणाध्यासिं नवनिधयनुशासितां नवद्वारपुराधारो नवतारनिकेतनं नवनारायणस्तुतं नवदुर्गानिषेविता नवनाथमहानाथो नवनागविभूषणं नवरत्नविचित्राङ्गो नवशक्तिशिरोदधितम् दशात्मकं दशभुजं दशदिक्पतिवन्दितं दशाध्यायो दशप्राणो दशेन्द्रियं नियामकं दशाक्षरमहामन्त्रो दशाशां व्यापि विग्रहम् एकादशादिभिं रुद्रैः स्तुतम् एकादशाक्षरं द्वादशोदण्डो द्वादशान्तनिकेतनम् त्रयोदशभेदाभिन्नं विश्वदेवाधिदैवतं चतुर्दशेन्द्रवरदश्चतुर्दशमणुप्रभुं चतुर्दशादिविद्याद्यं चतुर्दश जगत्प्रभुं साम पञ्चदश पञ्चदशेत्सिन्तांशो निर्मला षोडशाधारनिलय षोडशस्वरमातृकं षोडशान्तपदाभास षोडशेन्दुकलात्मकं कला सप्तदशीं सप्तदश सप्तदशाक्षरम् अष्टादशद्वीपपतिमष्टादशं पुराणकृत अष्टादशौषधे सृष्टिरष्टादशविधे अष्टादशलिपिव्यष्टिं समष्टिं ज्ञानकोविदम् एकविंशः पुमानेकं विंशत्यङ्गुलीपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपुरुषं सप्तविंशतितारेश सप्तविंशतियोगकृत द्वात्रिंशद्भैरवाधीशं चतुस्त्रिंशन्महाहृदम् शतत्रिंशत्तत्त्वसम्भूतिरष्टात्रिंशत्कलातनुः नमन्ते कोणपञ्चाशन्मरुद्वर्गं निरर्गलः पञ्चाशदक्षरश्रेणीं पञ्चाशद्रुद्रविग्रहं पञ्चाशद्विष्णुशक्तिशं पञ्चाशन्मातृकालय
द्विपञ्चाशद्वपुष्वेणीं त्रिशन्त्यक्षरसंशयं चतुष्षष्ट्यर्णनिर्णेतां चतुष्षष्टि कलानिधिं चतुष्षष्टिमहासिद्धिं योगिनी वृन्दवन्दितम् अष्टषष्टिमहातीर्थं क्षत्रिभैरवभावना चतुर्नवतिं मन्त्रात्मा षण्णवत्यधिकप्रभुं शतानन्दशतधृते शतपत्रायते क्षणं शतानैकशतमक्कशतधारावरायुधं सहस्रपत्रनिलय सहस्रफणभूषणं सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् सहस्रनाम संस्तुत्यं सहस्राक्ष्यवलापः दशसहस्रफणप्रेतं फणैराजकृताशनम् अष्टाशीतिसहस्राद्यं महर्षिस्तोत्रयन्त्रिता लक्षाधीशप्रियतारो लक्षधारमनोमय चतुर्लक्षजपप्रेतं चतुर्लक्षं प्रकाशितं चतुर्शीतिलक्षाणां जीवानां देहसंस्थितम् कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः शिवाभ्यवादयोष्टकोटिं विनायकं धुरन्धर सप्तकोटिमहामन्त्रं मन्त्रितावयवद्युति त्रयस्त्रिंशत्कोटिसूरं श्रेणीप्रणतपादुकम् अनन्तं नामानन्तः श्रीरनन्तामनन्तशौकयत्त ॐ पुनर्स्यादिकं न्यासम उत्तरन्यासं मानसं पूजां च कृत्वाम् इति वैनायकं नाम्नां सहस्रमेदमेरितम् इदं ब्राह्मो मुहूर्ते यः पठतिं प्रत्यहं नरकरस्थं तस्य सकलमैहिकमोष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतिः कान्ति सौभाग्यमतिरूपदा सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशालितं जगत्संयमनं विश्वसंवादो वादपाटवम् सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् औणत्यं चकोलं शिलं प्रतापवीर्यमार्यतां ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वातिशायितं धनधान्याभिवृद्धेश्चं सकृदश्चं जपाद भवेतं वश्यं चतुर्विधं नृणां जपादश्यं प्रजायतेम् धर्मार्थं काममोक्षाणामन्नायास्येन साधनं शाकिने डाकिने रक्षो रक्षो यक्षोरगभयापहं साम्राज्यसुखदं चैवं समस्तरिपुमर्दनं समस्तकलहध्वंसीं दग्धबीजप्ररोहणं दुःस्वप्ननाशनं क्रुद्धस्वामि चित्तप्रसादनं षट्कर्माष्टं महासिद्धिं त्रिकालज्ञानसाधनं पराकृत्या प्रशमनं परचक्रं विमर्दनं शाङ्गग्रामरङ्गं सर्वेषामिदमेकं जयावहं सर्वबन्ध्यात्वदोषघ्नं गर्भरक्षैककारणं पठ्यतें प्रत्यहं यत्रं स्तोत्रं गणपतेरिदं देशे तत्र न दुर्भिक्षमेतयो दुरितानिचं न तदगृहं जहातिं श्रीर्यत्राहं पठयते स्तवम् क्षयकुष्ठं प्रमेहार्षं भगन्धरविशोषिका गुल्मं प्लीहान्नमश्मानमतिसारं महोदरं काशं श्वासं गुदावर्तं शूलं शोभादिसम्भवं शिरोरोगं वर्मेहिक्कं गण्डमालामरोचकं वातपित्तकफद्वन्द्वं त्रिदोषं जनितज्वरम् आगन्तु विषमं शीतमुष्णं चैकाहिकादिकम् इत्यादुक्तमनुक्तं वा रोगदोषादिसम्भवं सर्वं प्रशामयत्याशुं स्तोत्रस्यास्य सकृज्जपः सकृत्पाठेन संसिद्धं स्त्रीशूद्रपतितैरपिं सहस्रनाम मन्त्रोऽयं जपितव्यः शुभापत्तयम् महागणपते स्तोत्रं सकामप्रजपन्निदम् इक्षं सकलान् भोगाननुभूयेऽहं पार्थिवान्
मनोरथं फलैर्दिव्यं व्योर्मयाणैर्मनोरमै चन्द्रेन्द्रभास्करोपेन्द्रं ब्रह्मा शर्वादिशब्दमसुं कामरूपः कामगतिः कामतो विचरन्निहं भोक्त्यां यथेप्सितान् भोगानभीष्टान् सह बन्धुभिं गणेशानुच्चरो बुत्तं महागणपतये प्रियः नन्देश्वराद्यं सानन्दिं नन्दितः सकलैर्गणे शिवाभ्यां कृपयां पुत्रनिर्विशेषं च लालितः शिवभक्तः पुण्यकामो गणेश्वरवरातः पुणं जातिरस्मो धर्मपरः सर्वभौमोऽभिजायते निष्कामस्तु जपं नित्यं भक्तं विघ्नेशतत्परम् योगसिद्धिं परं प्राप्यं ज्ञानवैराग्यसंस्थितं निरन्तरोदितानन्दं परमानन्दसंविदि विश्वोत्तरणे परे पारे पुनरावृत्ते वर्जितं लीनो वैनायकेत्याम्निं रमते नित्यनिर्वृता यो नामभिर्हूणे दैत्यैरर्चयेत पूजयन्नरं राजानो वश्यतां यान्तिं रिपवो यान्ति दाशताम् मंत्रा सिद्ध्यन्ति सर्वेऽपि सुलभास्तस्य सिद्धयं मूलमन्त्रादपि स्तोत्रमिदं प्रियतरं मम नभस्ये मानसि शुक्लायां चतुर्थ्यां मम जन्मनिं दुर्वाभिर्नामाभ्यं पूजां तर्पणं विधिवच्चरेत् अष्टद्रव्यैर्विशेषेण जुहुयादभक्तिसंयुतं तप्येप्सितानि सर्वाणि सिद्ध्यन्ति यत्र न संशयम् इदं प्रजप्तं पठितं पाठितं श्रावितं श्रुतं व्याकृतं चर्चितं ध्यातं विश्वेष्टमभिनन्दितम् इहामुत्र च सर्वेषां विश्वेश्वर्यं प्रदायकं स्वच्छन्दचारिणापयेशं येनायं धार्यते स्तवः स रक्ष्यते शिवोद्भूतैर्गणैरद्योष्टकोटिभिः पुस्तके लिखितं यत्र गृहे स्तोत्रं प्रपूजयेत् तत्र सर्वोत्मा लक्ष्मी सन्निधत्ते निरन्तरं दानैरशेषैरखिलैर्वृतैश्चं तीर्थैरशेषैरखिलैर्मखैश्चं न तत्फलं विन्दतिं यद्गणेशं सहस्रनाम्नां स्मरणेन सत्यम् एतानां नाम सहस्रं पठते तेन मनो प्रत्यहं प्रोजिहाणं सायं मध्याह्ने वां त्रिश्रवणमथवां सन्ततं वाजनो यहं स्यादैश्वर्यधौर्यप्रभवतीं च सत्तां कीर्तिमुच्चैस्तनोतिं प्रत्युहं हन्ति विश्वं वशयतिं सुचिरं वर्धते पुत्रपौत्रे अकिङ्क्षणोऽपि मत्प्राप्तिश्चिन्तको नियताशनं जपेतु चतुरो माशान् गणेशार्चन तत्परं दरिद्रतां सन्मूलमूल्यं सप्तजन्मानुगामपि लभते महत्तिं लक्ष्मीमित्यज्ञां परमेश्वरीम् आयुष्यं वीतरोगं कूलमति विमलं सम्पदश्चार्तदानः कीर्तिर्नित्यावदातं भणेत्तिरभिणवाकान्तिरव्याधिभव्या पुत्रा सन्तः कलत्रं गुणवद्दभिमत्तं यद्यदेतच्च सत्यं नित्यं यः स्तोत्रमेतत् पठतिं गणपते अस्तस्य हन्ते समस्तम् ॐ गणञ्जयो गणपतिर्हेरम्बोधरणीधरं महागणपतिर्लक्ष्यप्रदक्षिप्रसादन अमोघसिद्धिरमृतं मन्त्रश्चिन्तामणिर्निधि सुमङ्गलो बीजमाशापूरको वरदः शिवम् काश्यपो नन्दनो वाचा सिद्ध्यो धुन्धिविनायकं मोदकैरेभिरत्रैकविंशत्यां नामभिः पुमान् यः स्तौति मद्गतमनो मदाराधनतत्परं स्तुतो नाम्नां सहस्रेणं तेनाहं नात्र संशयम् नमो नमः सुरवरपूजिताङ्ग्रग्रहे नमो नमो निरूपममङ्गलात्मने नमो नमो विपुलपदैकसिद्धये नमो नमः कलिकलभाननायतेम् इति श्रीगणेशपुराणे उपासनाखण्डे महागणपति प्रोक्तं गणेशसहस्रनामस्तोत्रं सम्पूर्णं ध्यानशूली गणेश भगवान की जय। अथ गणेशस्तोत्रम्।
अधुना शृणु देवस्यं साधनं योगदं परं साधयित्वां स्वयं योगिं भविष्यसि न संशयं स्वानन्द स्वविहारेणं संयुक्तश्चं विशेषतः सर्वसंयोगकारित्वादं गणेशो मायया युतं विहारेण वेनश्च अयोगो निर्मायिकस्मितं संयोगाभेदहीनत्वादं भवहां गणनायकम् संयोग अयोगयोर्योग पूर्णयोग स्तव योगिनं प्रह्लाद गणनाथस्त्वं पूर्णो ब्रह्ममयः परम् योगेन तं गणाधीशं प्राप्नुवन्तश्च दैत्यपं बुद्धे सा पञ्चधाम्धा जातं चित्तरूपा स्वभावतं तस्य मायां दिधां प्रोक्ता प्राप्नुवन्ति ह योगिनः तं विद्धिं पूर्णभावेनं संयोगायोगवर्जितम् क्षिप्तं मूढं च विक्षिप्तमेकाग्रं च निरोधकं पञ्चत्था चित्तवृत्तिश्चं सा माया गणपस्य वै क्षिप्तं मूढं च चित्तं च यत् कर्माणि च विकर्मणिं संस्थितं तेन विश्वं वैचलतिं स्वस्वभावत्तम् अकर्मणि च विक्षिप्तं चित्तं जानीहि मानदं तेन मोक्षं वाप्नोति शुल्कगत्यां न संशयम् एकाग्रमष्टत्तां चित्तं तदेवैकात्मधारकं सम्प्रज्ञातं समाधिस्थं जानीहिं साधु सत्तमं निरोधसङ्गितं चित्तं निवृत्तिरूपधारकम् असम्प्रज्ञातयोगस्थं जानीहि योगसेवयां सिद्धिर्नानाविधां प्रोक्तं भ्रान्तिद्धं तत्र सम्मतां माया सा गन्नाथस्यं त्यक्तवय्या योगसेव्याम् पंचधाम चित्तवृत्तिश्चं बुद्धिरूपां प्रकीर्तितां सिद्ध्यर्थं सर्वलोकश्चं भ्रमयुक्तां भवन्ति यत्तहं धर्मार्थकाममोक्षाणां सिद्धिर्भिन्नां प्रकीर्तितां ब्रह्मभूतकरे सिद्धिस्तैयक्तव्यां पञ्चधा सदां मोहदां सिद्धिरत्यन्तमोहधारकतां गतां बुद्धिश्चैव स सर्वत्रं ताभ्यां खेलते विघ्नपः बुद्ध्यां यद बुद्धियते तत्र पश्चान्मोहः प्रवर्तते अतो गणेशभक्त्यां समायया वर्जितो भवेत् पञ्चधां चित्तवृत्तिश्चं पञ्चधा सिद्धिमादरात् त्यक्त्वा गणेशयोगणं गणेशं भज भावतं तत्तः स गणराजस्य मन्त्रं तस्मै ददौ स्वयं गणानां त्वेति वेदोक्तं सवित्तिं मुनिसत्तमं तेन सम्पूजितो योगी प्रह्लादेन महात्मना ययोगित्समुदो दक्ष स्वर्गलोकं विहाय सां प्रह्लादश्च तथा साधु साधयित्वं विशेषतं योगं योगीन्द्रमुख्यं स शान्तिसद्धारकोऽभवत् विरोचनाय राज्यं स ददौ पुत्राय दैत्यपः गणेशभजने योगिं संशक्तः सर्वदा भवत् सगुणं विष्णुरूपं च निर्गुणं ब्रह्मवाचकम् गणेशेन धृतं सर्वं कन्लांसेन न संशयम् एवं ज्ञात्वा महायोगिं प्रह्लादोऽभेदमाश्रितं हृदिं चिन्तामणिं ज्ञात्वा भजदन्यभावनं स्वल्पकाले ह दैत्येन्द्र शान्तियोगपरायणः शान्तिं प्राप्तो गणेशेनैकभावो भवत्परं शापश्चैव गणेशेन प्रह्लादस्य निराकृतम् न पुनर्दुष्टसङ्गेण भ्रान्तोऽभुन्मयी मानदम् एवं मदं परित्यज्यं ह्येकदन्तसमाश्रयात् असुरोऽपि महायोगी प्रह्लाद स बभूवहम् एतत् प्रह्लादमाहात्म्यं यः शृणोति नरोत्तमम् पठेदवां तस्य सत्तं भवेदेप्सेतदायकम् इति मुद्गलपुराणोक्तं प्रह्लादकृतं गणेशस्तोत्रं सम्पूर्णं ध्यानस्फूले गणेश भगवान की जय। अथ गणेशपञ्चरत्नस्तोत्रम् मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिसेभदैत्यकं नताशुभां सुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं न बोधितार्कभास्वरं न मातसुरारिनिर्जरं न ताधिकापदोद्धरं
सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये प्ररान्तपं निरन्तकारम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेभवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्भचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय ग्रन्थणम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्नमादरेण योऽणवहं प्रगायतिं प्रभातकं हृदि स्मरन् गणेश्वरम् अरोगतां दोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति शोचिरात् यते श्रीशंकर भगवता कृतो गणेश पंचरत्न स्तोत्रम संपूर्णम ध्यान से बोलिए गणेश भगवान की जय। अथ गणेश पंचामर स्तोत्रम ललाटपट्टलुण्ठितामलन्दुरोचिरुद्भटिं वृतातिवज्रस्वरोत्सरत्किरीटितेजसिं फटाफटत्फटत्स्फुरत् फणाभयेन भोगिनां शिवाङ्कतः शिवाङ्कमाश्रय्य क्षीशोरतिर्ममम् अदभ्रविभ्रमं भ्रमद्भुजा भुजङ्गफूर्तकृतैर्निजाङ्कमानिनीशतो निशम्य नन्दिनः पितुस्त्रशङ्कुचन्तमम्बिकां कुचान्तरं यथां विशन्तमध्यबालचन्द्रभालपालकं भजेम् विनादिनन्दिनेश विभ्रमं पराभ्रमन्मुखस्वमातृवेणीमागतां स्तनं निरीक्ष्य साम्भ्रमात् भुजङ्गे शङ्करापहृत्य पितृमङ्कमागतं ततोऽपि शेषभूतकृतकृतातिचित्तकृतं नुमः विजृम्भमाणनन्दिनीं घोरघोणधूर्धुरध्वनिप्रहासभासिताशमम्बिका समृद्धिवर्धिनम् उदित्वरं प्रसित्वरं क्षरत्तरं प्रभावरं प्रभातभानुभास्वरं भवस्वशम्भवं भजेम् अलङ्गृहीतचामरामरीजनातिबीजनं प्रभातलोलितालकं नवेन्दुभालबालकम् विलोलदुल्ललल्ललामसुन्दरन्दमण्डितं शतुण्डमण्डमालिवक्रतुण्डमिड्यमाश्रयम् प्रफुल्लमौलिमाल्यमल्लिकामरन्दलीलिहामिलन्निलिन्दमण्डलीक्षल्लैनयं स्तवित्यलम् त्रयी समस्तवर्णमालिकां शरीरिणीव तं सुतं महेशितुर्मतङ्गजाननं भजाम्यहं प्रचण्डविघ्नखण्डनः प्रबोधने सदुत्तरं समर्दिसिद्धिसाधनां विधानबन्धुरम् सबन्धुरुस्तु मे विभूतयें विभूतिपाण्डुरं पुरःसरसुरावलिर्मुखाणुकारिसिन्दूरम् अरालशैलबालिकालकान्तकान्तचन्द्रमौलिकान्तिशोधमादयन्मनोनुराधयन् गुरौ सुसाध्य साधवं धियां धनानि साधयन् शेषलेखनायको विनायको मुदेस्तुण
रसाङ्गयङ्गनवेन्दुवत्सरे शुभे गणेशितो स्थितो गणेशपञ्चकाचामरं व्यधातु मापतिम् पतिः कविव्रजस्य यः पठेत् प्रतिप्रभातकं सपूर्णकामनो भवेद्विभाननं प्रसादभाक् क्षात्रत्वं वसतां काश्यां विहितय्यं यतः स्तुतिः ततश्छात्रैरधितय्यं वैदुष्यं वर्धयत्ययम् इति श्रीकविपत्युपन्नामक उमापते शर्मद्वेदिं विरचितं गणेशपञ्चचामरस्तोत्रं सम्पूर्णं। ध्यान से बोलिए गणेश भगवान की जय। अथ धुन्धिराजपूजंग प्रयात स्तोत्रम्। उमाङ्गोद्भवं दन्तिवक्त्रं गणेशं भजे कङ्कणे शोभितं धूम्रकेतुं गले हारमुक्तावलीशोभितं तं नमो ज्ञानरूपं गणेशं नमस्तेम्। गणेशेकदन्तं शुभं सर्वकार्ये स्मरन्मन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यसिद्धिर्भवेत् तं नमो बुद्धिकान्तं गणेशं नमस्तेम्। कुठारं धरन्तं कृतं विघ्नराजं चतुर्भिर्नखैरेकदन्तैकवर्णम् इदं देवरूपं गणं सिद्धिनाथं नमो बालचन्द्रं गणेशं नमस्तेम्। शिरः सिन्दूरं कुङ्कुमं देहवर्णं शुभैभाधिकं प्रीयते विघ्नराजं महासङ्कटक्षेदणे धूम्रकेतुं नमो गौरीपुत्रं गणेशं नमस्तेम्। तथा पातकं क्षेदितुं विष्णुनामं तथा ध्यायतां शङ्करं पापनाशं यथा पूजितं षण्मुखं शोकनाशं नमो विघ्ननाशं गणेशं नमस्तेम्। सदा सर्वदा ध्यायतामेकदन्तं सदा पूजितं सिन्दूरारक्तपुष्पं सदा चर्चितं चन्दनकुङ्कुमक्तं नमो ज्ञानरूपं गणेशं नमस्तेम्। नमो गौरीदेहं मलोत्पन्नतुभ्यं नमो ज्ञानरूपं नमः सिद्धिपन्तं नमो ध्यायतामर्चतां बुद्धिदं तं नमो गौरीपत्यं गणेशं नमस्तेम्। भुजङ्गं प्रयातं पठेदयस्तु भक्त्यं प्रभाते नरस्तन्मयैकाग्रचित्तं क्षयं यान्ति विघ्नां दिशः शोभयन्तं नमो ज्ञानरूपं गणेशं नमस्तेम्। इति श्रीधुण्डिराजभुजङ्गप्रयातस्तोत्रं सम्पूर्णं। ध्यान से बोलिए गणेश भगवान की जय। अथ गणपतेस्तवः ऋषिर्वाचम्। अजं निर्विकल्पं निराहारमेकं निरानन्दमानन्दमद्वैतपूर्णं परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेमम्। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेमम्। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गणेशं भजेमम्। जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेमम्। रजो योगतो ब्रह्मरूपं श्रुतिज्ञं सदा कार्यसक्तं हृदाचिन्त्यरूपं जगत्कारणं सर्वविद्यानिदानं परब्रह्मरूपं गणेशं नता स्मः। सदा सत्ययोग्यं मुदाक्रीडमानं सुरारेण हरन्तं जगत्पालयन्तम् अनेकावतारं निजाज्ञानहारं सदा विश्वरूपं गणेशं नमामम्। तमो योगिनं रुद्ररूपं त्रिनेत्रं जगत्तारकं तारकं ज्ञानहेतुम् अनेकागमस्वं जनं बोधयन्तं सदा सर्वरूपं गणेशं नमामम्।
नमः स्तोमहारं जनाज्ञानहारं त्रयीवेदसारं परब्रह्मसारं मुनिज्ञानकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः निजैरोषधिस्तर्पयन्तं कराद्यसूरोघाणकलाभिसुधास्त्रविणीभिं दिनेशांशुसन्तापहारं द्विजेशं शशाङ्कं स्वरूपं गणेशं नमामः प्रकाशस्वरूपं नमो वायुरूपं विकारादिहेतुं कलाधारभूतम् अनेकक्रियाणेकशक्तिस्वरूपं सदा शक्तिरूपं गणेशं नमामः प्रधानस्वरूपं महत्तत्त्वरूपं धराचार्यरूपं दिगीशादिरूपम् असतसत्स्वरूपं जगद्धेतुरूपं सदा विश्वरूपं गणेशं नतास्मम् त्वदीये मनस्तापयत्यङ्घ्रयुग्मे सनो विघ्नसङ्घातपीडां लभेतं लसत्सूर्यबिम्बे विशाले स्थितोऽयं जनो ध्वान्तपीडां कथं वा लभेतं वयं भ्रामितां सर्वथा ज्ञानयोगादलब्धा स्वागृघ्रं बहुन् वर्षपूगान् इदानीमवापतस्तवैवं प्रसादात् प्रपन्नान् सदां पाहि विश्वम्भरात्यम् एवं स्तुतो गणेशस्तु सन्तुष्टो भुवनमहामुनिं कृपयां परयोपेतोऽभिधातुमुपचक्रमम् इति श्रीमद्गर्गऋषिप्रणीतो गणपतेस्तत्तवः सम्पूर्णः ध्यान बोले गणेश भगवान की जय। अथ गणेशस्तुराजं भगवान् उवाचम् गणेशस्य स्तवं वक्ष्यं कलौघ्षतिथि सिद्धिदं न न्यासो न च संस्कारो न होमो न च तर्पणं न मार्जनं च पञ्चाशतसहस्रजपमात्रतहं सिद्ध्यत्यर्चन्नतः पञ्चशतं ब्राह्मणभोजनात्। ओम अस्य श्री गणेशस्त्वराज मंत्रस्य भगवान् ऋषि सदाशिव ऋषि अनुष्टुपछन्दं श्री महागणपतिर्देवतां श्री महागणपति वित्यर्थं जपे विनियोगहम् विनायकैकभावना समर्चनं समर्पितं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकं यदर्पितं सदर्पितं नवान्यधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृत विजातिकृत स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययातविग्रहं गणाधिपं त्वमष्टमूर्तिरीशशूनुरेश्वरस्त्वमम्बरं च शम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितक्षितिर्निशाकर प्रभाकरश्चराचरं प्रचारहेतुरन्तराय शान्तिकीर्तनैकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृतेब्धिमन्दिरं समस्तवेदवेदवादसत्कलां कलापमन्दिरं महान्तराय कृत्मोऽर्कमाश्रितोऽन्दरुं परम् सरत्नहेमघण्टिकां निनादनुपुरस्वनैर्मृदङ्गतालनादभेद